ध्येयमन्त्रः नमस्कारः। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम् संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम् संस्कृतस्य संस्कृतस्य सदा सदा भक्तो भक्तो वन्दे संस्कृतमातरम् संस्कृतमातरम् संस्कृतस्य कृते जीवन संस्कृतस्य कृते तस्य यजन कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम् हिन्दुधर्मं समाजं च पवित्रां संस्कृतिं तथा संरक्ष्य कुर्यामा विश्वं शान्ति समन्वितम्। शांति शांति शांति। महोदय भवान् चन्द्रशेखर महोदय भवान् होस्ट अपि अस्ति इति कृत्वा एकवारं पश्यतु तत्र ये बहिरागत्य स्थितवन्तः चेत् भवान् अन्तः प्रवेशयतु। अस्तु महोदय अस्तु निश्चयेन। तत्र केचन वेटिंग रूम मध्ये आगच्छन्तः सन्ति कारणम् एतत् किञ्चित् लिमिटेड अस्ति इति मन्ये अहं न जानामि भवान् पश्यतु। अस्तु महोदय अहं पश्यामि। वयम् इदानीम् आरम्भं कुर्मः। अन्ये योजयन्ति तत्र इदानीं गत सप्ताहे वयं शत्रुप्रत्ययस्य पुल्लिङ्गरूपाणां सप्तविभक्तीनाम् अभ्यासं कृतवन्तः। तत्र स एकः मुख्यविषयः अस्माकं गतसप्ताहे समाप्तः। इदानीम् अद्य अस्माभिः नवीनविषयः आरब्धव्यः। शत्रुप्रत्ययस्य स्त्रीलिङ्गे कथं रूपाणि भवन्ति इति अद्यतनविषयः अस्माकं। शत्रुप्रत्ययस्य स्त्रीलिङ्गे कथं रूपाणि भवन्ति इति विषयः। तर्हि तस्मिन् विषये अपि तत्र अहं किञ्चित् मम हस्ते किञ्चित् सिद्धता अस्ति, तदाधारेण वयम् अग्रे गच्छामः। स्क्रीन् शेर् करिष्यामि। एकनिमेषः। स्क्रीन् द्रष्टुं शक्नुवन्ति इति मन्ये। रैट्। शत्रुशानच् इति विषयः। तत्र शत्रुप्रत्ययः स्त्रीलिङ्गे स्त्रीलिङ्गरूपं भवति। पश्यामः वयं साक्षात् विषयं प्रत्येव प्रविशामः। पश्यतु, सामान्यतः पठति पठन्ति इति पठधातु पठधातोः प्रथमपुरुष एकवचनं पठति इति भवति। तत्र तस्य बहुवचनं पठन्ति इति भवति। लिखति इति वयं स्वीकुर्मः। लिखति इति स्वीकुर्मः चेत् लिखति इति प्रथमपुरुष एकवचनं, बहुवचनं प्रथमपुरुष बहुवचनं भवति लिखन्ति इति। तत्र पश्यतु, अत्र किञ्चित् भेदः अस्ति। बालिका वाक्यद्वयं पश्यामः। बालिका पठन्ती अस्ति इति। पश्यतु, प्रथमं तु पठन्ति इति प्रथमपुरुषस्य बहुवचनं रूपमस्ति, तत्र ह्रस्वः अस्ति। परन्तु यदा वयं हेषः भेदः अस्ति, यदा शत्रुप्रत्यये वयं पश्यामः चेत् शत्रुप्रत्ययान्तशब्दस्य स्त्रीलिङ्ग बहुवचनं भवति। बालिका पठन्ती अस्ति इति भवति। बालिका पाकं कुर्वती अस्ति इति अस्ति। तत्र भेदः अस्ति। एकत्र पठन्ति इति नुम् इति एकः आगमः भवति मध्ये। कुर्वती इत्यत्र नुम् इति आगमः नास्ति। तर्हि बालिका पठन्ती अस्ति, बालिका पाकं कुर्वती अस्ति इति उभयत्र भेदः अस्ति। तत्र वस्तुतः सः मुख्यविषयः अस्ति। अर्थात् कुत्र पठन्ति इति नुमागमसहितं भवति, कुत्र नुमागमः न भवति इति विषयः वस्तुतः अस्माभिः चिन्तनीयः। पुल्लिङ्गे तु तथा नासीत्। स्त्रीलिङ्गप्रकरणे एषः विषयः महत्त्वपूर्णः। कुत्र
नुमागमः भवति, कुत्र नुमागमः न भवति इति विषयः। तर्हि तदर्थं कश्चन तत्र शास्त्रीयः सम्प्रदायः अपि अस्ति। ओके, एकनिमेषः। किञ्चित् भवान् किञ्चित् चन्द्रशेखर महोदय भवान् तद् वेटिङ्ग् पश्यन् अस्मि महोदय तत्र। अस्तु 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 अस्तु, चिन्ता नास्ति कदाचित्। अस्तु अस्तु। तर्हि तत्र कुत्र नुमागमः कस्मिन् कस्मिन् प्रयोगे नुमागमः भवति, कस्मिन् कस्मिन् प्रयोगे नुमागमः न भवति इति अवगमनाय कश्चन सरलः उपायः अस्ति। सः सरलः उपायः इदानीम् अत्र दृश्यते। तत्र सर्वेषामपि क्रियापदानां पश्यतु, इदानीम् एकैकं किञ्चित् क्रियापदस्य वयं विश्लेषणं कुर्मः। लिखति इति क्रियापदं वयं स्वीकृतवन्तः। तत्र के वर्णाः तत्र सन्ति तस्मिन् पदे, लिखति इति पदं, तस्मिन् पदे के वर्णाः सन्ति इति वयं पश्यामः। पश्यतु, तत्र लिखति इत्यस्य के वर्णाः भवन्ति? ल, इ, ख, अ, इ। यावश्शक्यं भवन्तः वक्तुं प्रयत्नं कुर्वन्तु, तेषां भवतः अभ्यासः भवति। द्वितीयमस्ति एतत् पठतु। यदा भवन्तः कार इति किञ्चित् पार्श्वे स्थापयतु, चिन्ता नास्ति, अहं जानामि, कारणं तथा महान् समयः भवति। पश्यतु, रकार इति उच्चारणं नास्ति, तदहं केवलं भवतां ज्ञानाय। रेफः इति उच्यते, रेफः। रकारः इति न उच्यते। अकार वर्णात्कारः इति नियमः। वर्णानाम् उच्चारणकाले सरलतायै वर्णात्कारः इति, कारः इति एकः प्रत्ययः अस्ति। वर्णात्कारः यदा अकाराः, इकारः, उकारः इत्यादिकं भवति, परन्तु केवलं रेफः इति प्रयुज्यते। तत्र रकारः इति सामान्यतः न उच्यते। वदति चेत् दोषः नास्ति। अस्तु, अग्रे गच्छामः। तर्हि नेक्स्ट् तर्हि नेक्स्ट् इदानीं नेक्स्ट गायति भक्षयति जानाति इदानीं पश्यामः। तर्हि तीतः पूर्वं कः स्वरः इति अस्माकं विषयः। सर्वत्र की पश्यतु, अत्र सर्वत्र ति, अन्ते ति अस्ति। तीतः पूर्वं कः स्वरः भवति इति विषयः। पश्यतु, अत्र तीतः पुरतः अ गायति इत्यत्र। पश्यतु, भक्षयति इत्यत्र तीतः पूर्वं अ, जानाति इत्यत्र तीतः पूर्वं आ अस्ति, ददाति इत्यत्र तीतः पूर्वं आ अस्ति, शक्नोति इत्यत्र तीतः पूर्वं ओ अस्ति। अत्रापि एवमेवं पश्यतु एकवारं। तीतः पूर्वं लिखति इत्यत्र अकारः, करोति इत्यत्र तीतः पूर्वं उकारः, पश्यति इत्यत्र
अकारः पश्यति इत्यत्र पश्यति इत्यत्र अकारः, क्रीडति इत्यत्र अकारः अकारः, कृणोति इत्यत्र ओकारः ओकारः ओकारः। एवं तीतः पूर्वं कः स्वरः इति अस्माभिः अवगन्तव्यं भवति प्रथमम् एतस्य रूपसिद्धिनिमित्तं। तर्हि तदर्थमेव इतोपि एकाभ्यासः पश्यतु। तीतः पूर्वं कः स्वरः वदति। तर्हि वद अकारः पुनः ति, वद प्लस अ प्लस ति इति वदति। तर्हि अत्र तीतः पूर्वं कः स्वरः अकारः, अकारः अत्र स्वरः भवति, अकारः स्वरः भवति। तर्हि अग्रिम केषाञ्चन धातूनां विषये वयम् एवं पश्यामः, तेषां तीतः पूर्वं कः स्वरः इति वयं पश्यामः। गच्छति अकारः पश्यतु अकारः आकारः आकारः एकम् अहं दर्शयामि। जानाति, वयं क्रियापदं पठामः। जानाति, जानाति इत्यत्र तत्र किं भवति? तीतः पूर्वम् अकारः, तीतः पूर्वम् आकारः, आकारः अस्ति। क्षम्यतां, तत्र कश्चन मुद्रणदोषः अस्ति। आकारः अस्ति, अत्र करेक्ट् अस्ति। करोति इत्यत्र ओकारः अस्ति। इत्यत्र आकारः, आनाति इत्यत्र आकारः, ओकारः भवति। इकारः अस्ति, इकारः अस्ति, इतः पूर्वम् इकारः अस्ति। चिनोति इत्यत्र ओकारः अस्ति। इदानीं नुं व्यवस्थां पश्यामः। इदानीं कुत्र नुम् इति एकः आगमः भवति। नुम् इति आगमः। शास्त्रे आगमः अपि भवति, आदेशः अपि भवति। आदेशः भिन्नः, आगमः भिन्नः। आदेशः इत्युक्ते एकया दृष्ट्या रीप्लेसिङ्ग् अस्ति। एकस्य स्थाने अपरः वर्णः आयाति, तर्हि आदेशः इति। तदर्थम् एवं पाठनाय बालकानाम् अवबोधनाय एकं वाक्यं वयं वदामः, स्थाने शत्रुवद आदेशः इति। स्थाने शत्रुवद आदेशः, स्थाने शत्रुवद आदेशः इति। शत्रु कथं करोति? शत्रु किं करोति? आगच्छति, तं निष्कास्य तत्र उपविशति, तर्हि शत्रुवद् आदेशः। परन्तु यदा आगमविषये एवं वदति, भाले पुण्ड्रवद् आगमः। पुण्ड्रं नाम भस्मलेपनं कुर्वन्ति खलु, पुण्ड्रः इति, त्रिपुण्ड्रम् इत्युच्यते। भस्मलेपनं करोति कुत्र? भाले, ललाटे। तर्हि तथा तत्तु शोभां वर्धते, तत्तु ललाटस्य नाशं न करोति। तत् अडिशनल् अस्ति, आगच्छति, एडिङ्ग् भवति। तर्हि आगमः मित्रवद् भवति, आदेशः शत्रुवद् भवति। अर्थात् आगमः रिप्लेस् न करोति, एडिशन् अस्ति। आदेशः तु रिप्लेस् अस्ति इति भेदः। आगमः आदेशः इति भेदः अस्ति। अत्र नुम् इति आगमः भवति। नुम् इति आगमे वस्तुतः वर्णद्वयम् इत्संज्ञकवर्णाः सन्ति, मकारः अनन्तरम् उकारः। तयोः द्वयोः वर्णयोः लोपः भवति। तद् मकारः, एतत् सर्वं स्वरनिमित्तं तत्र दत्तमस्ति। भिन्नभिन्नस्वराणां निमित्तं वा अथवा तत्र स्थाननिश्चितिनिमित्तं वा, कुत्र भवेत् इति दर्शयितुं वा, एवं भिन्नभिन्नकारणेन इत्संज्ञकवर्णाः भवन्ति। यदा इत्संज्ञकवर्णाः तथा भवन्ति। अन्यथा वयं चिन्तयामः, अरे अत्र वर्णः आगतः अस्ति, तदनन्तरं भवान् स्वयं वदति अरे तस्य वर्णस्य लोपः भवति इति। तर्हि किमर्थम् एतत् अभ्यासः किमर्थं करणीयः? प्रथमं दर्शयति, तदनन्तरं लोपः भवति इति वदति, तर्हि किमर्थम् एतस्य कः लाभः इति। सर्वेषामपि इत्संज्ञकवर्णानां भिन्नभिन्न उद्देशः भवति। यदा अत्र मकारः अस्ति, मकारः किमर्थं दत्तः इत्युक्ते सः आगमः कुत्र भवति इति दर्शयितुं नुमागमः। सः आगमः कुत्र भवति? यदा मकारः इत् भवति, अर्थात् एषः आगमः मित् आगमः अस्ति।
मित्तागमः मित्तागमः इत्युक्ते मकारः इत् भवति अत्र मकारः इत् भवति मित्तागमः भवति तत्र व्याकरणशास्त्रे एकं सूत्रम् अस्ति मिदचो अन्त्यात् परः इति मित् अचः अन्त्यात् परः मित्तागमः कुत्र भवति मित्तागमः भवति एकस्मिन् पदे अन्तिम अच् अन्तिमः स्वरः भवति अन्तिमस्वरोत्तरं नुम् आगमः भवति तर्हि पोसिशन् दर्शयितुं मित् अस्ति तत्र अर्थात् अयम् आगमः पदे यदा भवतां हस्ते पठत् इति शब्दः अस्ति चेत् नुम् आगमः कुत्र भवति पकारोत्तरं भवति वा ठकारोत्तरं भवति वा तकारोत्तरं भवति वा कुत्र भवति इति कथं निर्णयं कर्तुं वयं शक्नुमः नुमागमः तदर्थं मित् अस्ति तर्हि मित् इति दृष्ट्वा अस्माभिः किं ज्ञातव्यं पठत् इत्यत्र अन्तिमः स्वरः कः इति द्रष्टव्यं तर्हि पठत् इत्यत्र अन्तिमस्वरः नाम पकारोत्तर ठकारोत्तर अकारः अन्तिमः स्वरः तदनन्तरम् आयाति तर्हि पठन्त इति रूपं भवति पठन्त पठत् इति अस्ति पठत् इति ते तस्य अन्तिम अकारात् पूर्वं भवति सर्वदा मित्तागमाः पदे अन्तिमस्वरोत्तरं भवति अन्तिमस्वरानन्तरं मित्तागमः भवति इति तस्य नियमः एतद् किञ्चित् भिन्ननियमः एतद् वस्तुतः अत्र चर्चनीयः विषयः नास्ति तथापि भवताम् अवगमनाय अहम् एतद् उक्तवान् तर्हि सर्वेषामपि इत्संज्ञकवर्णानां किञ्चित् प्रयोजनं तु अस्ति एव सर्वेषामपि प्रयोजनम् अस्ति तत् कदाचित् पोसिशन् निमित्तं भवति कदाचित् स्वरनिमित्तं भवति स्वराणां महत्त्वं बहु अस्ति संस्कृते तेन कारणेन बहूनाम् इत्संज्ञकवर्णानाम् उद्देशः स्वरविधानमस्ति उदात्त अनुदात्त स्वरित इति स्वरविधानायापि तत्र भवति तत्र अनुबन्धः इत्युच्यते तेन कारणेन मित्संज्ञकवर्णानाम् अपरनाम अस्ति अनुबन्धः इत्युच्यते मकारः अनुबन्धः अस्ति अत्र रैट् एतावत् पर्याप्तम् अस्मिन् समये अनन्तरं वयं यदा व्याकरणस्य वयम् अधिकम् अभ्यासं कुर्मः तदा वयम् अग्रे पश्यामः इदानीं पश्यतु ति लट् लकारः प्रथमपुरुष एकवचनम् अस्माभिः द्रष्टव्यमस्ति तीतः पूर्वम् अकारः नुम् भवति तीतः पूर्वं यदि अकारः भवति तत्र नुम् आगमः भवति तीतः पूर्वम् अकारः भवति चेत् नुम् आगमः भवति तीतः पूर्वम् अभिन्नस्वरः अर्थात् अकारभिन्नस्वरः अकारेतरस्वरः यदि अकारं त्यक्त्वा अन्यस्वराः भवन्ति तत्र नुम् न भवति इति सामान्यरूपेण एतत् टेबल् अस्ति तस्य नियमः शत्रुस्त्रीलिङ्गे लट् लकारः प्रथमपुरुषः एकवचनं तत्र तीतः पूर्वम् अकारः तत्र नुम् भवति तीतः पूर्वं यदि अभिन्नस्वरः इत्युक्ते अकार अवर्णेतरवर्णः अवर्णं त्यक्त्वा अन्यवर्णाः भवन्ति तत्र तु नुम् न भवति इति नियमः न भवति इदानीं वयं पश्यामः अत्र अहं किञ्चित् प्रयत्नं कृतवान् दर्शयितुं वस्तुतः पुस्तकेपि अस्ति परन्तु पुस्तकापेक्षया अत्र तु किञ्चित् वयं स्क्रीन् मध्ये द्रष्टुं किञ्चित् इतोपि सरलं भवति इति अहं कृतवान् अस्मि पश्यामः वयम् इदानीम् अस्माभिः रूपनिर्माणं करणीयं शत्रुप्रत्ययस्य पुल्लिङ्गेपि करणीयं शत्रुप्रत्ययस्य स्त्रीलिङ्गेपि करणीयम् अस्माभिः तत्र उदाहरणाय अहम् उपरि दर्शितवान् अस्मि वदति प्रथमम् अस्माभिः किं द्रष्टव्यं तीतः पूर्वं कः स्वरः इति तदनन्तरं पुल्लिङ्गशब्दः वक्तव्यः पुल्लिङ्गे शत्रुप्रत्यये कथं भवति इति तदनन्तरं स्त्रीलिङ्गे शत्रुप्रत्यये कथं भवति इति तत्र स्त्रीलिङ्गे करणसन्दर्भे अस्माभिः द्रष्टव्यं भवति तीतः पूर्वं कः स्वरः भवति तस्य आधारेण अस्माभिः करणीयं भवति एतदेक एक्सर्सैस् अस्ति तर्हि वयम् इदानीं वयम् आरम्भं कुर्मः प्रथमः शब्दः अस्ति शृणोति तर्हि भवन्तः वदन्तु तीतः पूर्वं कः स्वरः तर्हि कथं भवति रूपं
शृण्वन् शृण्वन् भवति पुल्लिङ्गे स्त्रीलिङ्गे शृण्वति भवति नुमागमः न भवति नुमागमः न भवति किमर्थं न भवति तीतः पूर्वम् ओकारः अस्ति तीतः पूर्वम् ओकारः अस्ति अग्रिमरूपं किमस्ति वदतु प्रेषयन् तीतः पूर्वम् अकारः रैट् भवताम् एवं त्वरा न करणीया क्रमशः गच्छतु तीतः पूर्वं कः वर्णः अकारः तर्हि शत्रुप्रत्यय पुल्लिङ्गे कथं भवति प्रेषयन् स्त्रीलिङ्गे प्रेषयन्ति सत्यं करेक्ट् अग्रे उत्तिष्ठति तीतः पूर्वम् अकारः उत्तिष्ठन् उत्तिष्ठन्ति उत्तिष्ठन्ति इति करेक्ट् सरलमस्ति खलु अग्रे अस्तु स्मरति अकारः अकारः स्मरन्ति स्मरन्ति रैट् स्मरन् इति भवति पुल्लिङ्गे स्त्रीलिङ्गे स्मरन्ति नुमागमः भवति रैट् शक्नोति ओकारः शृण्वन् शक्नुवन् शक्नुवन् इति भवति खलु शक्नुवन्ति प्रथमपुरुष बहुवचनं सर्वदा स्मरतु प्रथमपुरुष बहुवचनं सर्वदा अस्माभिः स्मर्तव्यं तर्हि शक्नुवन् तदनन्तरं शक्नुवति इति भवति रैट् शक्नोति इति भवति एकवारं पश्यामः कथं भवति रैट् शक्नोति इति भवति एवम् अग्रे निन्दति अकारः निन्दन्ति रैट् पश्यामः निन्दति रैट् अग्रे योग्यम् आकारः क्रीणाति आकारः क्रीणाति क्रीणति वा क्रीणाति वा क्रीणाति इति रूपमस्ति आकारः भवति क्रीणन् इति पुल्लिङ्गे भवति क्रीणति इति तत्र किं भवति क्रीणति इति भवति कुत्र शत्रुप्रत्ययस्य स्त्रीलिङ्गे क्रीणाति इति न भवति खलु क्रीणन्ति इति रूपमस्ति खलु पुल्लिङ्गे सत्यं अस्तु एवम् एकनिमेषः सत्यं तत्र तदेव भवति क्रीणति इत्येव भवति रैट् क्रीणति इत्येव भवति अग्रे आह्वयति अकारः आह्वयन्ति सत्यम् आह्वयन्ति इति रूपं भवति अग्रिमं पृच्छति अकारः पृच्छन्ति सत्यम् अकारः भवति नुमागमः भवति रैट् स्वीकरोति ओकारः स्वीकुर्वति इति भवति तर्हि भवन्तः ज्ञातवन्तः इदानीम् अग्रे शत्रन्तरूपाणि कथं भवति इति पश्यामः हरति इति शत्रन्तरूपमस्ति हरति इत्यस्य किं भवति हरन्ति इति रूपं भवति करोति कुर्वति इति रूपं भवति अत्र अहं प्रयत्नं कृतवान् परन्तु मम प्रयत्नः पूर्णरूपेण सफलः न जातः किञ्चित् इतस्ततः गतम् एनिवे वयं पठितुं शक्नुमः पश्यामः पश्यति स्त्रियां कथं भवति पश्यति रैट् पश्यन्ति नमस्करोति किं भवति नमस्कुर्वति रैट् एतदेव किञ्चित् मम तत्र लैनिङ्ग् इतस्ततः गतं त्यजतु चिन्ता नास्ति भवन्तः पठितुं शक्नुवन्ति भक्षयति रैट् स्नाति स्नानन्ति कथं भवति
स्नाति भवति स्नाति स्नाति भवति वा स्नति वा अलङ्करोति अलङ्कुर्वती कुर्वति अलङ्कुर्वति करेक्ट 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 गणयति गणयन्ति that's right बिभेति बिभ्यन् बिभ्यति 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 प्राप्नु ओ तत्र एकनिमेषः तत्र मम मुद्रणे तत्र दोषः जातः इदानीम् अहम् इतः दर्शयामि एकनिमेषः बिभेति बिभ्यति तद् दर्शयितुं कष्टं भवति अस्तु भवन्तः वदन्तु बिभेति इत्यस्य किं स्यात् बिभ्यति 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 इति स्यात् तदनन्तरं प्राप्नुवती प्राप्नुवति प्राप्नुवति सत्यं सत्यं प्राप्नुवति रोदिति रोदिति इति किं स्यात् रुदति रुदति इति भवति रुदति इति भवति रुदति इति भवति रोदिति रुदति इति भवति अग्रे रचयन्ति सत्यं सत्यं पुनः किमस्ति रचयति इति रचयन्ति इति भवति रैट् रैट् योग्यम् इदानीं कुत्र स्मः वयम् एकनिमेषः क्रीडति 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 जानाति जानाति जानति इति भवति जानति इति भवति तदनन्तरं महोदय स्नाति स्नाति स्नति न स्नाति परन्तु जानाति जानति क्रीणाति क्रीणति प्रथमपुरुष बहुवचनं पश्यतु गणानुसारं रूपे भेदः भवति प्रथमपुरुष बहुवचनं पश्यतु स्नान्ति इति अस्ति अत्र तु जानन्ति इति अस्ति तत्र भेदः ओके जानति एतद् वस्तुतः शास्त्रीयनियमः नास्ति एतत् शॉर्टकट अस्ति एतस्य शॉर्टकट मध्ये भवता किञ्चित् लाजिक् करणीयं भवति यदा स्नाति तस्य प्रथमपुरुष बहुवचनं स्नान्ति पाणिनिना आचार्येण एवं न पाठितवान् अस्ति पाणिनिना आचार्येण एवं कृतमस्ति सूत्राणि दत्तवान् अस्ति तदहं वदामि अनन्तरं वदामि भवतां हस्ते पुस्तकमस्ति तत्रापि परिशिष्टे वयं पश्यामः तद् अहं सूचयामि एतत् शॉर्टकट अस्ति तर्हि तत्र अस्माभिः प्रथमपुरुष बहुवचनं द्रष्टव्यं तर्हि जानाति इत्यस्य प्रथमपुरुष बहुवचनं किं भवति जानाति इत्यस्य प्रथमपुरुष बहुवचनं नाम जानन्ति इति अस्ति तर्हि जानति इति भवति तथा जानति रैट् संगृह्णाति संगृह्णति संगृह्णाति याति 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 चिन्नन्ति चिन्नति चिन्नति चिन्तन्ति इति अस्ति खलु तस्य बहुवचनं चिनति इत्यस्य चिन्तन्ति इति बहुवचनं नैनं चिन्तन्ति शस्त्राणि नैनं दहति पावकः एवं तर्हि ददाति इत्यस्य ददति इति भवति सञ्चिन्वति सञ्चिन्वति इति सञ्चिन्वन्ति इति भवति तदनन्तरं बध्नाति बध्नति इति भवति न दृश्यते महोदय सम्यक् कुप्यति कुप्यति तत्र कुप्यन्ति आरोहति आरोहति तावदेव आरोहति आरोहन्ति भवति अवरोहति चेत् अवरोहन्ति भवति इत्यादि प्रयोगाः भवन्ति सामान्यतः तीतः पूर्वं दृष्ट्वा इदानीं वयं तत्र इदानीं तत् कर्तुं प्रयत्नं कृतवन्तः तथा एतद् योग्यम् इदानीं वयं तत्र पश्यामः उदाहरणं पश्यामः तत्र किमस्ति एषा किं कुर्वती अस्ति शत्रन्तं पश्यामः वर्तमाने प्रथमपुरुष एकवचनं
ति पूर्वः स्वरः तदनन्तरं इदानीं किञ्चित् शुद्धाशुद्धं पश्यामः शुद्धं वा अशुद्धं वा इति वयं पश्यामः तत्र इदानीं रूपाणि तत्र दत्तवन्तः तत्र शुद्धरूपम् अस्ति वा एतत् अथवा अशुद्धम् अस्ति वा रूपे दोषः अस्ति वा शुद्धं वा अशुद्धं वा इति तत्र पश्यामः महोदय एक प्रश्नः चिनत्ति अकारः एव खलु चिनत्ति परन्तु चिन्दति इति उत्तरं ददाति चिन्तति इति कस्मिन् अभ्यासे अस्ति इतः पूर्वं पूर्वस्मिन् पुटसङ्ख्या 20 अस्ति महोदय दशमं दशमम् एकनिमेष शृणोति प्रेषयति क्रीडति आह्वयति गच्छति पश्यति नमस्करोति भ्रमति अलङ्करोति गणयति बिभेति प्राप्नोति रचयति चिनत्ति अर्थात् चिनत्ति तत्र किमुक्तम् तत्र चिनत्ति इत्यस्य चिन्दति इति अहमुक्तवान् न किमुक्तवान् चिन्तति इति चिन्तन्ति इति तत्र तस्य बहुवचनं भवति चिन्दन्ति चिन्दन्ति तत्र नुमागमः नास्ति इति भवत्याः प्रश्नः सत्यं न चिनत्ति तत्र ति इति तीतः पूर्वं स्वरः एव नास्ति खलु तीतः पूर्वं कुत्र अकारः अस्ति तत्र तकारः अस्ति तीतः पूर्वं स्वरः नास्ति तत्र भवती तीतः पूर्वम् अकारः इति चिन्तितवती परन्तु तथा नास्ति तत्र डबल् तकारः अस्ति चिनत्ति तर्हि तीतः पूर्वं तकारः अस्ति रैट् अस्तु महोदय तर्हि गच्छामः अग्रे शत्रन्तं कुर्वति इदानीं शुद्धाशुद्धविवेकः करणीयः अस्माभिः करोति कर्ताने वर्तमाने प्रथमपुरुष एकवचनं कुर्वन्ति इति शुद्धं वा अशुद्धं वा इति अस्माभिः चिन्तनीयम् कुर्वन्ति इति प्रयोगः शुद्धं वा अशुद्धं वा अशुद्धं पूर्वस्वरः ओकारः किमर्थं तत्र ओकारः अस्ति तत्र करोति इति ओकारः अस्ति रैट् इदानीम् अग्रे एतत् करेक्ट् अस्ति वा न वा गच्छति शुद्धं वर्तमाने प्रथमपुरुष एकवचनं किं भवति गच्छन्ति तीतः पूर्वं कः स्वरः अकारः शुद्धं वा अशुद्धं वा शुद्धं रैट् अग्रे शृण्वन्ति एकनिमेषः शृण्वन्ति इति प्रयोगः वर्तमाने प्रथमपुरुषे एकवचनं किं भवति शृणोति तीतः पूर्वं कः स्वरः ओकारः तर्हि इदं रूपं शुद्धं वा न वा अशुद्धं पश्यामः रैट् अशुद्धं भवतां शुद्धं भवता उक्तं शुद्धमस्ति रूपम् अशुद्धमस्ति रैट् जानन्ति अग्रिमं जानन्ति आकारः अशुद्धं रैट् अशुद्धम् अग्रे क्रीणाति आकारः अशुद्धं क्रीणति इति भवति अशुद्धं रैट् अग्रे गणयन्ति गणयति इति अस्ति खलु गणयति इति प्रयोगः वर्तमाने गणयति शुद्धं रैट् बहु समयानन्तरम् एकं शुद्धं रूपं रैट् गणयन्ति अग्रे गणयति प्राप्नुवन्ति ओकारः अशुद्धं प्राप्नुवति भवन्तः सरि ज्ञातवन्तः रहस्यं ज्ञातवन्तः शार्ट्कट् अस्ति चेत् वयं शीघ्रम् अवगच्छामः इतोपि भवन्तः शार्ट्कट् ज्ञातवन्तः शत्रन्तं
रैट् पश्यामः अग्रिमं तिष्ठन्ति तिष्ठति आत्माने तिष्ठति तिष्ठति अकारः अकारः शुद्धम् अकारान्त शुद्धम् शुद्धं रैट् रैट् अग्रे शक्नुवन्ति वर्तमाने नोति ओकारः ओकारः अशुद्धम् अशुद्धम् अशुद्धं रैट् नेक्स्ट् परिशीलयन्ति आत्माने परिशीलयति शीलयति अकारः अकारः शुद्धम् शुद्धं रैट् रैट् शुद्धं नेक्स्ट् व्यवहरन्ति व्यवहरति अकारः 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 शुद्धम् शुद्धम् अकारः शुद्धं रैट् अनुगृह्णाति अनुगृह्णाति अकारः अकारः अशुद्धम् अशुद्धम् हे भवन्तः पुस्तके उत्तरं दृष्ट्वा न वदन्ति खलु न महोदय शार्ट्कट् उपयुज्य इतोपि शार्ट्कट् न करोतु अहं यत् दर्शयामि तद् मैक्सिमम् शार्ट्कट् अस्ति इतोपि पृष्ठतः एतस्य उत्तरमस्ति तद् दृष्ट्वा न वदतु न महोदय रैट् अग्रिमम् अन्विष्यन्ति अन्विष्यति अन्विषति अकारः अकारः शुद्धम् अन्विष्यति शुद्धं शुद्धं रैट् रैट् अग्रे स्मरति स्मरन्ति न अकारः स्मरति स्मरति अकारः अशुद्धम् अशुद्धम् आम् तत्र स्मरन्ति इति भवेत् सत्यं न स्मरन्ति स्मरन्ति इति भवेत् रैट् प्रविशन्ति प्रविशति प्रविशति अकारः शुद्धम् शुद्धम् ह्रस्वः अकारः तत्र शुद्धं स्मरन्ति शुद्धं पाहिजे अग्रे अवरोहति अकारः शुद्धम् रैट् बध्नन्ति बध्नाति आकारः अशुद्धम् अशुद्धम् बध्नाति इति आकारः तत्र अशुद्धं रैट् रैट् योग्यम् इदानीं वयं किञ्चित् क्रियाम् अभ्यासं कुर्मः एषा क्रीडति इदानीं वयं ज्ञातवन्तः अर्थात् कुत्र नुमागमः भवति कुत्र नुमागमः न भवति इति तीतः पूर्वम् इति प्रथमपुरुष एकवचनं रूपं पश्यामः तस्य तीतः पूर्वं यदि अकारः भवति तत्र नुमागमः भवति अभिन्नस्वरः भवति अर्थात् अकारेतरस्वरः यदि भवति तत्र तु किं भवति नुमागमः न भवति इति सामान्यतः एतस्य नियमः तत्र मूलतः तत्र किमस्ति तत्र केचन वयं जानीमः यदा यदा भवतां पुस्तके भवन्तः किञ्चित् पेज् नम्बर् 57 यदि स्वीकरोति तत्र एकः भागः अस्ति भवतां पुस्तके पेज् नम्बर् 57 57 मध्ये परिशिष्टं 2 शत्रुप्रत्यये स्त्रियां नुं न इति व्यवस्था इति नुं न इति तत्र एकं परिशिष्टमस्ति तत्र भवन्तः पेज् 58 भवति महोदय पेज् अहं न जानामि एकनिमेषः परिशिष्टं मध्ये अस्ति परिशिष्टम् एकं तत्र अस्ति 57 एव अस्ति द्वितीय परिशिष्टं 58 मध्ये पश्यतु एतदस्ति परिशिष्टं 2 इति अहं दर्शितवान् अस्मि अत्र परिशिष्टं 2 मध्ये तत्र भवन्तः अनन्तरं यदा समयानुसारं भवन्तः व्याकरणनियमाः के वस्तुतः तद् द्रष्टुं शक्नुवन्ति भवन्तः जानन्ति दशगणेषु धातवः विभक्ताः सन्ति तत्र नित्यम् अपि नुमागमः भवति कुत्रचित् नुमागमः विकल्पेन भवति अर्थात् नुमागमपक्षेपि रूपं भवति नुमागमं न इत्यपि रूपं भवति कुत्रचित् न भवति अर्थात् कदापि नुमागमः न भवति इति त्रिप्रकारकं भवति
शत्रुप्रत्यय नित्यं नुमागमः विकल्पेन नुमागमः नुमागमः न भवति इति तत्र त्रिधा दर्शयति। तत्र पश्यतु प्रथमगणीयानां नित्यं भवति, चतुर्थगणीयानां नित्यं तत्र नुमागमः भवति, दशमगणीयानां तत्र चोरयन्ति इत्यादि रूपाणि भवन्ति, तत्रापि नित्यं भवति। प्रेरणार्थक निच् यदा पाठयति वादयति वाचयति प्रेर इत्यादि यत्र निच् प्रत्ययान्तः शब्दः तत्र सर्वत्र नुमागमः भवति, निश्चयेन भवति। प्रेरणार्थक निच् इति भवति। यदा वयं वदामः न प्रेरणार्थक निच् इत्युक्ते पठति इति शब्दः। एकः पठति अपरः तं पाठयति, तर्हि पाठयति इति शब्दः निचन्तशब्दः, तत्र निच् इति प्रत्ययः भवति। निच् इति प्रत्ययः भवति। पठति इति सामान्यप्रयोगः, पाठयति इति प्रेरकक्रिया इति वदति, तत् प्रयोजकक्रिया इति उच्यते। निच् निच् इति प्रत्ययः भवति। यदा पठति पठन्तं प्रेरयति इति पाठयति, पठन्तं प्रेरयति इति पाठयति। यदा शृणोति शृणोति शृण्वन्तं प्रेरयति इति श्रावयति, श्रावयति इति रूपं भवति। तत्र एवमेवं पश्यति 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 इत्यस्य कथं भवति? पश्यति इत्यत्र निच् मध्ये दर्शयति दर्शयति, पश्यन्तं प्रेरयति इति तत्र दर्शयति इति। चलति चलति चालयति चलति चालयति, करोति करोति कारयति, कुर्वन्तं प्रेरयति इति कारयति कारयति। एवमेवं भिन्न भिन्न क्रियापदानि भवन्ति। ते रूपाणि तानि क्रियापदानि निचन्तरूपाणि इति उच्यन्ते। तानि निचन्तरूपाणि अथवा वयं सामान्यरूपेण प्रयोजकक्रिया इति वयं वदामः। तेषां सर्वगणीयानामपि प्रयोजकक्रिया भवति, सर्वगणेषु अपि प्रयोजकक्रिया भवति। तर्हि सर्वेषामपि प्रयोजकक्रियाणां तत्र कथं सर्वासामपि प्रयोजकक्रियाणां किं भवति? नुमागमः भवति। नुमागमः भवति। यदा पाठयति इति अस्ति, पाठयति अस्ति चेत् पाठयन्ती अस्ति, पाठयति पाठयन्ती अस्ति, वादयति वादयन्ती अस्ति, श्रावयति श्रावयन्ती अस्ति, कारयति कारयन्ती अस्ति। तर्हि सर्वेषामपि निचन्तरूपाणां कॉमन नियमः, सामान्य नियमः नुमागमः भवति। तर्हि नित्यं कुत्र कुत्र भवति? प्रथमगणीयानां, चतुर्थगणीयानां, दशमगणीयानां, तदनन्तरं प्रेरणार्थक निच् यत्र भवति तत्र। भवतां पुस्तके यदा भवन्तः गणपाठः इति पश्यति, आन्लैन् मध्ये अपि तत् प्राप्नोति, तद् डौन्लोड् कर्तुं शक्नुवन्ति PDF। भवन्तः एकवारं गणपाठं पश्यतु। अन्यथा भवतां हस्ते रूपचन्द्रिका इति पुस्तकं स्यात्। रूपचन्द्रिका इति पुस्तके तत्र गणेषु रूपाणि दत्तानि सन्ति। तत् पूर्णविवरणं कर्तुम् इदानीं समयः अस्माकं तथा न भवति। विकल्पेन कुत्र कुत्र भवति इति, यदा षष्ठगणे तुदादिगणः, षष्ठगणे विकल्पेन भवति। तत्र स्त्रीलिङ्गे तुदति इत्यपि रूपमस्ति, तुदन्ती इत्यपि रूपमस्ति। उभयमपि शुद्धं, कारण तत्र नुमागमः वैकल्पिकः अस्ति, ऑप्शनल अस्ति। रूपं भवति न भवति, उभयतापि रूपाणि भवन्ति। द्वितीये गणे 14 धातूनां न एवं वैकल्पिकम् अस्ति। तत्र धातवः अधः दत्तः अस्ति। तत्र याति भाति स्नाति वाति द्राति इत्यादि धातवः अनन्तरं भवन्तः पठितुं शक्नुवन्ति, भवतां पुस्तके अस्ति तत् सर्वं। तर्हि तत्र द्वितीये गणे 14 धातूनां केवलं वैकल्पिकमस्ति। स्नाति पश्यतु, स्नाति इत्यपि भवति, स्नान्ति इत्यपि भवति, वैकल्पिकं भवति। मुद्रणदोषः अस्ति तत्र, मुद्रणदोषे तत्र तु स्नाति स्नाति इति दत्तमस्ति, परन्तु स्नाति अपि भवति, स्नान्ति अपि भवति। भविष्यत् सर्वगणीयानां भविष्यति वैकल्पिकं भवति, भविष्यति वैकल्पिकं भवति सर्वेषामपि गणीयानां। यदा करिष्यन्ति इत्यपि रूपमस्ति, करिष्यति इत्यपि रूपमस्ति, तत्रापि मुद्रणदोषः अस्ति, किञ्चित् वैकल्पिकमस्ति।
अर्थात् पठिष्यति इत्यपि रूपमस्ति, पठिष्यन्ति इत्यपि रूपं भवति, परन्तु एतस्य प्रयोगः बहु न्यूनः भवति। अस्तु, इदानीं नुमागमः न भवति, नुमागमः न भवति इत्यत्र द्वितीयगणीयानां नुमागमः न भवति, तृतीयगणीयानां नुमागमः न भवति, जुहोत्यादिगणः। तदनन्तरं पुनः सप्तमगणीयानां रुधादिगणः तत्र न भवति, अष्टमगणीयानां न भवति, नवमगणीयानां न भवति। एतेषु गणेषु ये धातवः भवन्ति तेषां स्त्रीलिङ्गे शत्रुप्रत्यये नुमागमः न भवति। गणानां संख्या अधिका अस्ति, परन्तु रूपसंख्या धातूनां संख्या न्यूना भवति, कारण एतेषु गणेषु धातूनां संख्या बहु न्यूना अस्ति। अत्यधिक धातवः प्रथमगणे भवन्ति, भ्वादिगणे एव मोर् दान् 50% धातवः प्रथमगणीयाः भवन्ति, अन्य अवशिष्ट 50% धातवः एव अन्येषु नवगणेषु विभक्ताः सन्ति। तर्हि न भवति इति भवन्तः बहु कष्टं न चिन्तयन्तु, अरे अरे भवति इति अपेक्षया न भवति इति बहु अधिकमस्ति इति न चिन्तनीयं। न भवति इति वस्तुतः धातूनां संख्या बहु न्यूना अस्ति, तद् केवलं गणाः सन्ति बहवः, परन्तु तत्र गणे धातुसंख्या बहु अल्पा अस्ति, भवन्तः तदनन्तरं द्रष्टुं शक्नुवन्ति। तर्हि कुत्र कुत्र भवति? नित्यं प्रथमगणे भवति, चतुर्थगणे भवति, दशमगणे तत्र भवति नित्यं। विकल्पेन कुत्र कुत्र भवति? षष्ठगणे भवति, भवति, सर्वगणीयानामपि भवति। क्षम्यतां महोदय, तत्र भविष्यति काले करिष्यन्ति करिष्यति वा मुद्रणदोषः अस्ति। अस्तु, धन्यवादः। उभयत्रापि मुद्रणदोषः अस्ति, तद् प्रूफ् टैपो एरर्। धन्यवादः। न भवति इत्यस्य पश्यतु, तृतीयं, तत्र द्वितीयगणीयानां न भवति, तृतीयगणीयानां न भवति, पञ्चमगणीयानां न भवति, सप्तमगणीयानां न भवति, अष्टमगणीयानां न भवति, नवमगणीयानां न भवति इति तत्र तस्य नियमः। तस्य कृते व्याकरणनियमः तत्र दत्तः अस्ति, व्याकरणसूत्राणि अपि तत्र दत्तानि सन्ति। तस्मिन् विषये इदानीम् अहं किमपि न वदामि। तद् वयम् अनन्तरं यदा समयानुसारं सिद्धान्तकौमुदी इत्यादि ग्रन्थानाम् अध्ययनं यदि वयं कुर्मः तस्मिन् काले अहम् एतत् प्रतिपादयामि। कारणं तत् किञ्चित् टेक्निकल् अस्ति, तद् किञ्चित् केचन भवन्तः अवगच्छन्ति, केचन, परन्तु भवतां विषयः एतावत् पर्याप्तः। इदानीन्तनस्तरे एतत् कोलं पर्याप्तम् अस्माकं कृते। अर्थात् शत्रुप्रत्ययां नु व्यवस्था नित्यं विकल्पेन अनन्तरं न भवति इति। केजि क्लास् अर्थम् एतत् केजि क्लास् कृते एतत् पर्याप्तं, केजि क्लास् कृते एतत् पर्याप्तम्। इदानीं सप्ताहद्वयानन्तरं वयं यूजी मध्ये गच्छामः। अहं पुनरपि तत्रैव गच्छामि मम स्क्रीन् शेरिङ्ग् मध्ये। अतिशिशुगणे सत्यं सत्यं, भवन्तः सर्वे जानन्ति, अहं जानामि। दृश्यते वा? महोदय, पूर्वतनं यत्र वयं स्थितवन्तः ततः पुनः अग्रे गच्छामः। इदानीं नुमागमस्य व्यवस्थां वयं ज्ञातवन्तः, कुत्र भवति, कुत्र न भवति, कुत्र विकल्पेन भवति इति। एषः भवताम् अभ्यासः। गतसप्ताहे भवता अभ्यासः न कृतः, मम कृते एकस्यापि अभ्यासः न आगतः, पेण्डिङ्ग् अस्ति भवतां सर्वेषां। भवन्तः होम्वर्क् न कुर्वन्ति, शत्रुशानचि विषये होम्वर्क् न कुर्वन्ति। तर्हि अस्तु, नाम विनोदार्थम् उक्तवान्, परन्तु भवन्तः किञ्चित् लिखन्ति चेत् नवीनशब्दानां कथं भवति इति एकवारं पश्यति। पञ्चवाक्यानि यदि करोति एकसप्ताहे तर्हि किञ्चित् स्पर्शे भवामः, कीप् इन् टच् इति वयं वदामः, स्पर्शे भवामः, अन्यथा किं भवति, विस्मरणं भवति। अस्तु, नाम एषा क्रीडति, कथं परिवर्तनं करणीयम्? एषा क्रीडन्ती अस्ति इति एवम् अस्माभिः रूपाणि वाक्यानि करणीयानि। तरुणी हसति इति अस्ति, तर्हि वाक्यपरिवर्तनं कथं भवति? तरुणी हसन्ती अस्ति। रैट्, अग्रे। नर्तकी नृत्यति, नृत्यन्ती प्रथमम् अत्र यद् वाक्यमस्ति तत् प्रथमं पठामः,
तदनन्तरं परिष्कारं कुर्मः। तेन अभ्यासः अधिकः भवति। आम्, भवन्तः तत्र शार्ट्कट् न कुर्वन्तु, द्वयमपि पठतु। नर्तकी नर्तकी नृत्यति नर्तकी नृत्यन्ती अस्ति। योग्यं योग्यं योग्यम्। अग्रे महिला पश्यति महिला महिला पश्यन्ती अस्ति। योग्यं। छात्रा शृण्वती शृण्वती अस्ति। शृणोति तीतः पूर्वम् ओकारः नुमागमः न भवति, नुमागमः न भवति। छात्रा शृण्वती अस्ति। रैट्। गायिका गायति गायिका गायन्ती अस्ति। योग्यं योग्यं। बालिका चालयति चालयन्ती अस्ति। योग्यं। नेक्स्ट्। वृद्धा पठति अस्ति। गृहिणी सीव्यन्ती अस्ति। योग्यं। युवतिः खादन्ती अस्ति। अग्रे उषा धावन्ती अस्ति। अधिकारिणी चिन्तयन्ती अस्ति। सुन्दरी तिलकं धरति सुन्दरी तिलकं दन्ती अस्ति। इदानीम् इतोपि प्रथमाविभक्तेः कानिचन उदाहरणानि। वाक्ययोजनम् इति अस्ति। वाक्ययोजनम् इति अस्माकम् इदानीन्तन विषयः। नर्तकी नृत्यति, नर्तकी नृत्यति, जनान् आनन्दयति। नर्तकी नृत्यति, जनान् आनन्दयति। कथम् एकवाक्यं करोति? नर्तकी नृत्यन्ती जनान् आनन्दयति। नर्तकी नृत्यन्ती जनान् आनन्दयति इति अभवत् खलु? तर्हि अत्र नृत्यन्ती नर्तकी अधिक न भवति वा तत्र? चिन्ता नास्ति, भवतः एस्थेटिक् सेन्स् अहं गतसप्ताहे अपि उक्तवान्। तद् एकस्य मनोहारिता वाक्ये मनोहारिता नेत्रयोः भवति, भवतां विचारे भवति, दोषः नास्ति। भवान् यद् वदति तत्रापि दोषः नास्ति। संस्कृतस्य तादृश फ्लेक्सिबिलिटी अस्ति न, वयं कुत्रापि योजयितुं शक्नुमः। नृत्यन्ती नर्तकी जनान् आनन्दयति, योग्यं योग्यमस्ति, चिन्ता नास्ति। कः पृष्टवान्? माधव महोदयः वा? आमां, तर्हि तत्र नर्तकी यदा तत्र स्थित्वा किमपि भाषणं ददाति तर्हि तत् आनन्ददायी न भवति खलु। तर्हि नृत्यन्ती नर्तकी एव आनन्ददायी। योग्यं योग्यं योग्यं। नृत्यन्ती, वयमेव नृत्यन्ती नर्तकी जनान् आनन्दयति, योग्यम्। अस्तु, नेक्स्ट् अभ्यासान् कुर्मः। माता गायन्ती माता पाकं करोति। अस्तु अस्तु, इदानीं भवताम् आप्शन् उभयमपि सम्यक्। माता गायन्ती पाकं करोति इत्यपि भवतु, अथवा गायन्ती माता पाकं करोति इति वा भवतु। तत्र शुद्धविवेकः न करणीयः। अस्तु, काकलीं गायति। काकली इत्युक्ते रैम्स् इति वदति खलु। यदा बालकानां लघु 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 गीतानि गायन्ति, तद् बहु शिशवः यदा कुर्वन्ति रैम्स् इत्यादिकं, तत्सर्वं काकली, बालकानां विनोदः। महोदय, काकलन्ती गायिका बालिका स्नाति इति सम्यक्? काकलीं गायन्ती बालिका स्नाति, काकलीं गायन्ती बालिका स्नाति इति विपरीतं कर्तुं शक्यते शक्यते शक्यते, कापि चिन्ता नास्ति। अध्यापिका भवतां वर्धितः इत्यर्थः, भवन्तः तदापि चिन्तयितुं शक्नोति।
अध्यापिका लिखति छात्रान् बोधयति। तर्हि न मम उत्तरं मम एक वाक्यं मध्ये भवन्तः विपरीतमपि चिन्तयितुं समर्थाः जाताः इत्यर्थः। इत्युक्ते भवतां तद् शत्रुप्रत्ययः हाण्डि अभवत् इत्यर्थः इति भवन्तः एवमपि चिन्तयितुं शक्नुवन्ति। योग्यं। तर्हि मम कालर् टैट् भवति। सव्यसाचिनः। सत्यम्। अध्यापिका लिखन्ति छात्रान् बोधयति। अस्तु। बालिका रोदिति शालां गच्छति। रुदति बालिका शालां गच्छति। रुदति इति भवति। रोदिति अस्ति खलु। रुदति वस्त्राणि प्रक्षालयति आह्वयति कर्मकरी कर्मकारी प्रक्षालयन्ति मामिनी आह्वयति माता पिता मातरं सर्वत्र भ्रमति सीता मातरं अन्विष्यन्ति सर्वत्र भ्रमति पश्यति मयूरा मेघं पश्यन्ति केकां करोति। केका इति मयूराणां ध्वनिः केका इत्युच्यते। मयूराणि मयूरी भवन्ति खलु। मयूर्यः मयूरी इति मयूरस्य स्त्री। तर्हि ताः यद् ध्वनिं कुर्वन्ति तत् केका इत्युच्यते। मयूरस्य ध्वनिः केका। बहु कष्टम् अस्ति एतत् जल्पनं। किमपि नास्ति। जल्पनस्थगनं कष्टमस्ति। जल्पनस्थगनं कष्टमस्ति तत् सत्यं। गृहिण्यः पाककार्यं स्मरन्त्यः जल्पनं स्थगयन्ति। स्मरन्त्यः स्मरन्ति स्मरन्त्यौ स्मरन्त्यः इति बहुवचनं। बहुवचनमस्ति। विद्यार्थिन्यः श्लोकार्थं जानन्ति तृप्तिं प्राप्नुवन्ति। विद्यार्थिन्यः श्लोकार्थं प्राप्नुवन्ति। जानति इति भवति। गुड् गुड् योग्यम्। अग्रे शिक्षकाः छात्रान् कोपेन तर्जयन्ति। पृच्छत्यः कोपेन तर्जयन्ति। तत्र मुद्रणदोषः अस्ति। मम उद्देशः शिक्षिकाः इति अस्ति। तदेव स्त्रीलिङ्गप्रयोगः भवति। शिक्षिकाः छात्रान् पृच्छन्त्यः कोपेन तर्जयन्ति। गोपालिकाः क्षीरं दुहन्ति क्षीरं दुहन्त्यः कृष्णं स्मरन्ति। पिपीलिकाः शर्करां पश्यन्ति वेगेन धावन्ति। पिपीलिकाः शर्करां पश्यन्त्यः वेगेन धावन्ति। रैट् करेक्ट् अस्ति। अस्माकम् अड्जस्ट्मेण्ट् सम्यक् भवति। अर्थात् करेक्ट् सार्धसप्तवादनम् अभवत्। मम स्लैड्स् पर्फेक्ट् टीचिङ्ग् अस्ति। वस्तुतः तद् अद्य किञ्चित् न्यूनमासीत्। अहं तद् द्वितीयामपि करोमि इति चिन्तितवान्, परन्तु नुमागमविषये किञ्चित् प्रतिपादनीयमासीत्। तेन कारणेन मम तद् 10 निमेषाः तत्र अहं पार्श्वे स्थापितवान् आसम्। तेन तत् कार्यं समाप्तं। तर्हि भवन्तः अद्यतनवर्गम् एन्जाय् कृतवन्तः इति मन्ये। भवन्तः परन्तु मम भवतां पुरतः निवेदनं, भवन्तः किञ्चित् अभ्यासं कुर्वन्तु अन्येषां धातूनां। यदा भवतां हस्ते रूपचन्द्रिका इति पुस्तकमस्ति चेत् तत्र धातवः भवन्ति, तत् किञ्चित् पश्यन्तु। तद् आधारेण किञ्चित् प्रयत्नं, वाक्यनिर्माणं न भवति चेदपि रूपाणि कर्तुं प्रयत्नं कुर्वन्तु। तेन अभ्यासः भवति। तावदेव वक्तव्यम्। अग्रिमे
शुक्रवासरे रात्रौ वयं पुनः मिलामः इत्युक्ते मम शनिवासरस्य प्रातःकाले भवन्तः इदानीं वयम् अत्र इदानीं समापयामः धन्यवादः भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखं भवेत् ॐ शान्तिः शान्तिः शान्ति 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 धन्यवादः धन्यवादः महोदय शुभरात्रि सुप्रभातः सुप्रभातम् अस्ति मम वस्तुतः सुप्रभातम् अहम् अद्य केरळे अस्मि यदा तावत्पर्यन्तम् अहं महाराष्ट्रे आसम् इदानीं सप्ताहद्वयं केरलतः भवता सह वार्तां करोमि केरळे मम गृहे अस्मि अहं केरळे कुत्र केरळे अहम् एर्णाकुलं नगरे एर्णाकुलं पार्श्वे अस्मि एर्णाकुलम् इति जिल्ला एर्णाकुलं जिल्लायाः पश्चिमे तटे अरबसमुद्रस्य समीपे पार्श्वे अस्मि सुन्दरप्रदेशम् आम्